श्रीगुरुभ्यो नमः। हरिः ओम्। वैश्वानरागामीलुषे सजोषाः कथादाशे माग्निये बृहद्भाः अनोनेन बृहता वक्षथेनोपस्तु भागतु भमिन्नरोधाः मानिन्दतगे मां मह्यं रातिं देवो दिदो मर्त्यागस्वधावान् पाका आयगृत्सो अमृतो विचेता वैश्वानरो नृतामो यह्वो अग्निः सामद्बर्हामहे तिग्मभ्रष्टिः सहस्रारेता वृषभस्तु विष्मान् मदन्नगोरपागोढं विद्वानग्निर्मह्यं प्रेदो वोचन्मनीषां प्रताङ् अग्निर्बाभसद्दिग्मजं भस्तपिष्ठेन शोचिषागस्सुराधाः प्रगे मिणन्ति वरोणसधाम प्रिया मित्रसुचेतातो ध्रुवानि अभ्रातरो निघोषा नोऽव्यन्तः पतिरिपोनुजना गोदुरेवाः पापाः सन्तो अनृता सत्या इदं पदमाजनता गभीरम् इदं मे अग्ने कियाते पावकामीन ते गुरुं भारन्नमन्म बृहद्दाथति शतागाभीरय्यह्वं पृष्ठं प्रगासा सप्तधातो तमिन्वे एव सा मनसा मानमभिक्रत्वा पुनति धीतिरस्याः ससस्य चरमन्नधिचारु पृष्णेरग्रे रूपारोपितं जबारो प्रवाच्यं वचा सह्यं मे अस्य गुहा आहितमुपानिनिग्वादन्ति यदुश्रिया नामपमारे वव्रन्पाति प्रियं रूपो अग्रं पदं वेः इदमुत्तन्महे महामने कैयदुश्रिया सचातपूर्व्यङ्गौः यतस्या पदे अधिदीद्या आनङ्गुहारघुष्यद्राघुयद्वि वेद अधद्युदानः पित्रोऽसु च सामानतगुह्यं चारुपृष्णेः मातुष्पदे पारमे अन्तिषद्गोरवृष्णः शोचषः प्रगातस्य जिह्वा ऋतं वो ओचेन मासा पृच्छमा आनस्तवाशसा आजातवेदोगदीदं त्वमस्य क्षागसि यद्धविश्वं दिवि गदद्रवीणै यत्पृथिव्यां किन्नो अस्य द्रवीणं कद्धरत्नं विनो वोचो जातवेदश्च कित्वान् गुहाध्वानः परमय्यन्नो अस्य रेकोपदन्ननिदाना अगन्म कामरिगादा आवगुणा कद्धा वाममच्छा आगमेम रघवो न वाजम् कदा नो देवीरमृतस्य पत्नी सूरो वर्णेन ततन्नुषासाः अनिरेण वचासा फल्गवेन प्रतीत्येन कृधुना आतृपासाः अधाते अग्ने किमिहावादन्त्यनागुधास आसातास चन्ताम् अस्य श्रिये सामिधानस्य वृष्णोपसोरणे कन्दम आरोरोच वृषद्वसा आनसुदृशी एकरूपः क्षितर्णरागा पूर्वारो अद्योत् ऊर्ध्व ऊषण अध्वरस्य होतरग्ने तिष्ठा देवता आतागजीयान् त्वं हि विश्वामभ्यसि मन्मप्रवेधसश्चित्तिरसि मनीषाम् अमो रोहोतान्यासादिविक्ष्वा अग्निर्मन्द्रो वदुथे शुप्रचेताः ऊर्ध्वं भानुं साविते वा अश्रेन्मेते एव धूमं स्ताभागदुपद्यां यथा सोजोर्निरातिनी घृताचे प्रदक्षिणिर्देवता आतिमुरानः उदस्वरोर्नवजानाक्रः पश्वो आनक्तिसुधीतस्वमेकाः स्तीर्णे बर्हिषे समिधाने अग्ना ऊर्ध्वो अध्वर्युर्जोदुषानो अस्थात् पर्यग्निः पाशुपानहोतात्रिविष्ट्ये एति प्रतिवा उरानः परित्मना आमितुद्रोरेति होताग्निर्मन्द्रो मधुवचारिता वा द्रवन्त्यस्य वाजिनोषोकाभयं ते विश्वा भुवा नागदभ्राट् भद्राते अग्ने स्वनेकसन्द्रघोरस्यासतो विषोडसचारोः नयत्ते शोचस्तमा सावरन्तनध्वस्मानस्तन्वी ईरेप आधूः निगस्य सातुरुजने तोरवारिणमातरा पितरा नो चेदिष्टौ अधा मित्रो न सुधीतः पावको ओग्निर्देदागमानो शेषविक्षो दिरियं पञ्चजीजानं संवसा नास्वसारो अग्निं मानो शेषविक्षो उषुर्बुधामथर्यो ओनदन्तं शुक्रं स्वासं परुषन्न तिग्मं तवत्ते अग्ने हरितो घृतस्नारोहितासृज्वञ्च स्वञ्चाः हरिषासो वृषाणरजमुष्का देवता आतिमह्वन्तदस्माः ये हत्ते ते सहामाना अगासस्त्वेषासो अग्ने अर्चयश्चरन्ति शेनासो नदोपसनासो अर्थं तु विश्वनसो मारुतन्न शर्धाः अकार ब्रह्मा समिधानतुभ्यं शंसात्युक्थं यजाते व्योधाः होतारमग्निं मनोषो निषेदुर्नमस्यन्ता उषजः शंसा मायोः अयमिह प्राथमोधा आगधातृभिर्होतागजिष्ठो अध्वरेष्वीड्याः यमप्नावानो भृगावो विरुचिर्वनेषु चित्रं विभ्वं विषे
अग्ने कदाता आनुषग्भुवद्देवस्य चेतानं अधाहित्वा आदिगृभ्रे मर्ता आसो विक्ष्वीड्यं ऋतावानं विचेद सम्पश्यन्तोऽद्यामे वस्त्रभिः विश्वेशामध्वराणां हस्कर्तारन्दमे आशुं दोतं विवस्वातो विश्वागश्चरुषणीरभि आजबृहेतुमागवो भृगावानं विषेवीशे तमीं होतारमानुषक्चीकित्वां सन्निषेदिरे रण्वं पावकशोचशैगजिष्ठं सप्तधामाभिः तं शश्वातेषु मातृशवन आवीतमश्रीतं चित्रं सन्तं गुहाहितं सुवेदं कोचिदर्थिनं ससस्य गद्दिगोतासस्मिन्नोधं धृतसिधामन् रणयन्त देवाः महाग्निर्णमासारातः व्योवेरध्वरागसदमिधृता वा वेरध्वरस्यादूत्यान् विद्वानुभे अन्तारोदासी सञ्चिकित्वान् दूतगेकसे प्रतिभा उरानो विदुष्टारो दिव आरोधानानि कृष्णं तगे मरुषातः पुरोभाश्चारिष्ण्वा अर्चरवपोषामिदेकं यदब्रावीतादधाते गर्भं सद्यश्चिज्जातो भवसि दूतः सद्यो जात सतदृशा नमो जोगदस्य वातो अनुवाति शोचिः वृणक्ते तिग्मामातशेषो जिह्वा स्थिरा चिदन्ना वृणक्ते तिग्मामातशेषो जिह्वान् स्थिरा चिदन्ना आदिगते विजम्भैः तृषिगदन्ना तृषणा भवक्षा तृषन्दोतं कृणुते यह्वो अग्निः मातस्य मेलिं साचते निजोर्वन्दानाशन्नवा जगते हिन्वे अर्वा दूतं वो विश्ववेतसंहव्यवाहममर्त्यं यजिष्ठमृञ्जसे गिरा स हि वेदावसोचितिं महां आरोधानं दिवः स देवाङ् एह वक्षति स वेददेव आनमं देवाङ्गृतागते दमे दातिप्रियानि चिद्वसो सहोतासेदो दोत्यञ्चिकिद्वाङ्गन्तरीगते विद्वाङ् आरोधानं दिवः ते स्यामये अग्निगे एतदाशुर्हव्यदातिभिः यें पुष्यं तयन्धते ते रागाते सुवीर्यैः सवां सोविषन्विरे ये अग्नादाधिरे दुवाः अस्मे रागो दिवे दिवे सञ्चारन्तु पुरुस्पृहाः अस्मे वाजा आसगीरतां सविप्रश्चर्षणीनां शिवासामानुषाणाम् अतिक्षिप्रे वा विद्यते अग्ने मृळमहां आसिगीमादेव युञ्जनं ये यथा बर्हिरासदं समानोषेषु दुर्लभो विक्षुप्रावीरमर्त्यः दूतो विश्वेषां भुवत् ससद्मपरिणीयते होता मन्द्रो दिविष्टिषु उत पोतानिषीदति उतग्ना अग्निरध्वर उतो गृहपातिरुदमे उत ब्रह्मानुषीदति वेशिह्यध्वरे गतामुपवक्ता जनानां हव्याचमानुषाणां वेशीध्वस्य दूत्या वेशीध्वस्य दू वेशीध्वस्य दू वेशीध्वस्य दूत्या अय्यसृजोषो अध्वरं हव्यं मर्त्यस्य वोढावे अस्माकं जोष्यध्वरमस्माकं यज्ञमङ्गिरः अस्माकं शृणुधि हवं परीते दूलभोर्थोऽस्मान् अश्नोत विश्वताः येन रक्षासि दाशुषाः अग्नेतमद्याश्वन्नस्तोमये ह्रतन्न भद्रं हृदस्पृशं विद्यामात ओहैः अधाह्यग्ने क्रतोर्भद्रस्य दक्षस्य साधोः रथेर्हृतस्य बृहतो बभूथ एभृणो अर्कैर्भवानो अर्वाङ् स्वा अर्णज्योतिः अग्ने विश्वेभिस्व अग्ने अग्ने विश्वेभिस्वमन अनेकैः आभिष्टे अद्यगीर्भिर्गृणन्तो अग्ने दाशेम प्रते दिवोणस्तानयं तिषुष्माः तव स्वादिष्ठाग्ने सन्दृष्टिरिदाचिदह्न इदाचिदक्तोः श्रिये रुक्मोनरोचत उपाके घृतन्न पोतं तनोरारेपा शुचिहिरं तत्ते रुक्मोनरोचत स्वधा तत्ते रुक्मोनरोचत स्वधावः कृतञ्चिद्धिष्मासने विद्वेषोऽग्न इनोषिमर्तात् इत्थागजामानादृतावः शिवानः सख्या सन्तु भ्रात्राग्ने देवेषु युष्मे सा नो नाभिसदाने सस्मिन्नोधं भद्रन्ते अग्ने सहसिन्निने एकमुपाक सहसिन्निने भद्रन्ते अग्ने सहसिन्ननि एकमुपाक आरोचते सूर्यस्य ऋषदृशे दादृशे नक्तया चतुरोक्षतं दृश आरूपे अन्नं ऋषाह्यग्निशां खं जातस्तवानः
भृगद्भावनः शुक्रदेवैस्तन्नो रास्वसुमहो भूरिमन्म त्वदग्ने काव्यात्वन्मानीशास्तदुक्थाजागन्ते राध्यानि त्वदेतद्रवीणं वीरपेशा इत्थादि ये दाशुषे मर्त्याग तद्वाजीवाजम्भरो विहाग अग्ने स्वामग्ने प्रथमं देवगन्तो देवं मर्ता अमृतमन्द्रजिह्वं देशो गतधीभिर्दमो न संघोरम् आरे अस्मदमातिमारे अम्हा आरे विश्वान्दुर्मते यन्निपासि दोषा शिवस्साह सस्सो नो अग्नेयं देव आचित्ससे स्वस्ति यस्त्वामग्न इनधाते गतसृक्तस्ते अह्नं कृणवत्सस्मिन्नहं इनधाते गतसृक्तस्ते अह्नं कृणवत्सस्मिन्नहं ससद्युम्नेरभ्यस्तु प्रसक्षत्तवत्कृतवक्रत्वा जातवेदश्चिकित्वान् इद्मयस्ते जबरच्छमानो महो अग्ने अनेकमासा पर्यं सगीधानः प्रति दोषामुषा सम्पुष्यं मृगिं सा च ते घ्नन्न मित्रान् अग्निरीशे बृहतः क्षत्रियस्याग्निर्वादस्य परमस्य रागः तथा आतिरत्नं विधते गविष्ठो व्यानुषङ्मर्त्या आगस्वधावान् यच्छिद्यते पुरुषत्रागाविष्ठाचित्तभिष्टकृमा गच्छिदागाः कृधीष्वा अस्माङ्गदीतेरणागान्व्येनां सशिष्यथो विश्वागग्ने महश्चीदग्नेनासो अभीका ऊर्वादेवानामुतमर्त्यानां माते सखा आगस्वतमिद्रेषामगच्छातोकागतनागाकशयोः यथा आहत्यद्वासवो गौर्यञ्चित्पदिशिताममुञ्चतागतत्राः एवोश्वा अस्मन्मुञ्चताव्यं प्रतार्यज्ञे प्रतरन् आयोः प्रत्यग्निषुसामग्रामख्यद्विभातीनां सुमनारत्नधेयं यातमश्विना सुकृतो दुरो नमुत्सौर्यो ज्योतिषा देवयेति ऊर्ध्वं भानुं साविता देवो अश्रे द्रप्सं दविद्वद्गविशो न सत्त्वा अनुव्रतं वनो नोयन्ति मित्रोगत्सौर्यं दिव्या आरोहयन्ति यं सीमकृन्वन्तमासे वपृचेद्धुवक्षे मा अनावस्यन्तो अर्थं तं सो यह्वे स्पशं विश्वस्य जगातो वहन्ति बहिष्ठे बर्वहरन्यासितन्तोमव्यगन्नसीतं देववस्म दविद्धुतोर्ष्मगस्सोरसतरमेवाधुस्तमो अप्स्वा अन्तः अनागतो अनेबद्धः हतायन्यङ्गुत्तानो वा पद्यतेन कया आगातिस्वधिगा कोदादर्श दिवस्कम्भः समृतः पातिनाकं प्रत्यग्निषुषसो जातवेदा अख्यद्देवो रोचामा नामहोभिः आना आसत्यारुगागोर्थे एने आनासत्यो रुगागार्थे एने मय्यज्ञमुपानो गातमच्छा ऊर्ध्वं केतुं साविता देवो अश्रे ज्योतिर्विश्वस्मि भुवानाय कृण्वन् आप्राद्या वा पृथिवी अन्तरिक्षं विसौर्यो रश्मिभिश्चैकीतानः आवहन्त्यरुणेर्ज्योतिषागान्महे चित्रा रश्मिभिश्चैकीताना प्रबोधिगं ते सुवितागा देव्यो उषायीगते सुगजार्थेन आवां वहिष्ठा इहते वाहं तुरथा अश्वास उषसो व्युष्टौ इमे हि वां मधुपेगा आगसोमा अस्मिन् यज्ञे वृषणामादयेथाम् अनागतो अनेबद्धहतायन्यङ्गुत्तानो वा पद्यतेन कया आगातिस्वधिगा कोदादर्शदिवस्कम्भः समृतः पातिनाकम् अग्निर्होता नो अध्वरे वाजी सन्तरे नीयते देवो देवेषु यज्ञियाः परित्रिविष्ट्यध्वरय्यात्यग्निरथीरिव आदेवेषु प्रगोदधात् परिवाजापतिः कविरग्निर्हव्यान्यक्रमीत् दधत्रत्नानि दाशुषे अयस्रञ्जागे पुरोदयेव वाते सा मिध्यते द्युमाङ्गमित्रतम्भानः अस्याघा वीर एवातोऽग्नेरीषेतमर्त्याः दिग्मजं भस्समीलुषाः तमर्वन् तन्नसा निसिमारुषन्न दिवशुषं भरमृज्यन्ते दिवे दिवे बोधजन्मा हरिभ्यां कुमारस्साह देव्यः अच्छानहोत उदारं तत्यागाजता हरे कुमारात् साह देव्यात् प्रगाता सद्य आदादे एषवां देवावश्विना कुमारस्साह देव्यः दीर्घागोरस्तु सोमकः तय्युवन्दे वावश्विना कुमारं साह देव्यं दीर्घायो शङ्कृणोतन आसत्योगातुमुखवाङ्जीषे द्रवन्तस्य हराग उपानः तस्मागदन्धः सुषुमा सुदक्षा मिहाभे पित्वङ्गारते गृणानः
अवस्य शूराध्वानो नान्तेऽस्मिन्नो अद्य सवाने मन्दध्ये शंसात्युक्थमुषणे एव वेधाश्चीकृतुषे असुर्या आगमन्म कवर्णनिन्यं विदथा निसाधनृषागत्सेकं विपिपानो अर्चात् दिवगित्थाजी जनत्सप्तकारो नह्ना चिच्चक्रुर्वगुणा गृणन्ताः स्वा अर्यब्देदे सुदृशे एकमर्कैर्महज्योतेरुचुर्यद्धवस्तोः अन्धातमां सुदुधीता विचक्षेन्द्रभ्यश्चकारदतामो अभिष्टौ वक्षयेन्द्रो अमेतमृजेष्यो भयापप्रोरोदासे महित्वा अतश्चिदस्य महिमा विरेत्यभियो विश्वाभुवाना बभूव विश्वान् शक्रो नर्यान् विद्वान् अपोरेरे च सखे वर्णिकामयीः अश्मानञ्चिद्देवेभितुर्वचो भरव्रजङ्गो मन्तमुषितो विवोवृहो अपोवृत्रं वव्रिवां सम्पराहन् प्रावत्ते वज्रं पृथिवी सुचेताः प्रारणां समुद्र्यां नैनोः पतिर्भवञ्च वासाशोरधृष्णो अपोगतद्रिं पुरुहोतु दरदाराविर्भूवत्सरमा पूर्व्यन्ते स नो नेता वाजमादर्शिभोरिङ्गोत्रार्जुन्नोङ्गेरोभिर्गृणानः अच्छा कवीन्द्रे मनोगा अभिष्टौ स्वरशातामघवन्नाथामानम् ओतिभिस्तवेषणोद्युम्नहो ओतो निवागा वानब्रह्मादस्योरर्थ आदस्युघ्ना मनासाया ह्यस्तम्भुवत्ते कुत्ससख्ये निकामः स्वेगो नो निषादतं सरोपाविवाञ्चिकित्सधृतचिद्धनारी यासि कुत्सेन सरथामवस्युस्तोदो वातस्य हरियोरीशानः विज्रावाजन्नगध्ययोषन् कवरिगदहन् पार्यागभूषात् कुत्सागशिष्णामुषण्डबर्हेः प्रपित्वे अन्नहुयावं सहस्रा सद्योदस्योन् प्रमृणकुत्सेन प्रसोरश्चक्रं बृहतादभीके त्वं विप्रमृगागं शोषवां सामृजिष्वानेवैदथिनागारन्धीः पञ्चाशत् कृष्णानि वापः सहस्रात् कर्णपुरो ओजरिमा विदर्दः सूरा उपाके तन्वा अन्धधा नाविगत्ते चेत्यमृतस्य वर्पाः मृगोन् तन्वा अन्धधा नाविगत्ते धा नो विगत्ते चेत्यमृतस्य वर्पाः मृगोण हस्ते तवेशेमुषान सिंहो न भीम आगोधान बिभ्रात् इन्द्रं कामा आवसूयन्तो अग्मन् स्वरमेल्हेन सवाने चकानाः शवस्य वशमाना सा उक्थैरोको न रन्वा सुदृशे एव पुष्टिः तमिद्वयन्द्रं सहवं हुवे मेघस्ता चकार नर्या पुरोणि यो मावाते जरित्रे गभ्यं जन्नक्षो वाजम्भरात् स्पार्हराधाः दिग्मागदन्तर्षनिःपताति कस्मिंश्चोरमुहुके जनानाम् घोरागदर्गसमृतर्भवात्यधस्मानस्तन्वो बोधिगोपाः भुवो विता वामदेव सदीना भुवः सखा आवृको वाजा सातौ त्वामनुप्रमातिमा जागन्मोर्षंसो जरित्रे विश्वधस्याः एभिरन्द्रभेरन्द्रत्वागभिष्ट्वामगवद्भिरमघवन् विश्वा आजो जावोरद्युम्नेरभिसन्तो अर्यः क्षपो मादेम शरदश्च पूर्वीः हे वेदेन्द्रागवृषभागवृष्णे ब्रह्मा कर्मभृगावो नरथम् नोचिद्यथा न सख्या विगोषदसन्न उग्रो पिताता नूपाः नोष्टुतयं दृणो गृह्णानकृशं जरित्रे नद्यो ओनपीपेः अकारते हरिवो ब्रह्मणव्यं धिया स्यामरथ्य सदासाः त्वं हां इन्द्रतुभ्यं हक्षानुक्षत्रं ब्रह्मणा मन्यतद्योः त्वं वृत्रं शवासा जगन्वान् सुतसिन्धो गृहेणाजघ्रसानान् तव त्विषोजने मन्रे च तद्योरे तद्भूमिरभिगसा स्वस्यामन्योः विघागन्ता शुद्धाः पर्वातास आर्दन्धन्वान् आर्दन्धन्वान् सरयन्त आपाः भिडद्गिरिं शवासा वज्रामिष्णन्नाविष्कृण्वानः साहसान ओजाः वधेद्व्रत्रं वज्रेण मन्दसानः सरन्नापोजवासा हतवृष्णेः सुवीरस्ते जनितामन्नतद्योरिन्द्रस्य कर्ता स्वपस्तमोऽभूत् ययें जदानस्वर्यं सुवज्रमनापच्युतं सदा सोनभूम एकैच्छावगाति प्रभो महाराजा आकृष्टीनां पूर्वहोतगिन्द्राः श्रुतस्याभस्र सत्यमेण मनु विश्वे मदन्ति रातिं देवस्याग्रणतो मघोनाः सत्रासो मा अभवन्नस्य विश्वे सत्रामदा आसो बृहतो मदिष्ठाः सत्राभावोपसोपतिर्वसो नाम दत्रे विश्वा आदिथा इन्द्रकृष्टेः त्वमध प्रथमं जागामानो मे विश्वा आदिथा इन्द्रकृष्टेः त्वं प्रतिप्रवता आशगा नमहिं वज्रे नमघवन् विवृक्षः
सत्राहनं दाधे शन्तुं रमिन्द्रं महामापारं वृषभं सुवज्रं हन्तागो वृत्रं शिवासने तोतवाजं दाता मघानि मघवा सुराधाः अयं वृतश्च सुराधाः अयं वृतश्चातगते समेचेर्य आदिशो मघवा शन्वगेकाः अयं वाजं भरतिगं सनोत्यस्य प्रियासः सख्येस्याम अयं शन्वे अधजगन्नुतघ्नन्नगमुत प्रकृणते युधागाः यदा सत्यं कृण्वते मन्यमिन्द्रो विश्वं दृढं भागतकेजादस्मात् समिन्द्रो गा जगत्संहिरं न्यासमश्विगा मघवायोः पूर्वीः एभिरन्द्रभिरन्द्रतामो अस्य शाकैरागो विभक्तासं भरश्चवस्वाहा कियत्स्विदिन्द्रो अध्येति मातुह्यः पितुर्जानतिर्योजदान द्रो अध्येति मातुह्यः कियत् पितुर्जानतिर्योजदान यो अस्य सुष्मं हुकैरिगर्ति वातो न ज्योतस्तनयद्भिरभ्रैः क्षियन्तं त्वमक्षीयन्तं कृणोति यर्तिरेणुं मघवा समोहं विभञ्जानुरशनीमां विभद्योर्तस्तोतारं मघवा वसौधात् अयं चक्रमेषणत्सौर्यस्य न्येता शम्रीरमत्सृमाणम् आकृष्णयें जुहुरानो जीघर्तित्वचो बुध्नेरजासो अस्य गणो असिज्ञायजामानो न होता दव्यन्तगिन्द्रं सख्याय विप्रा अश्वागं तो वृषाणं वाजयन्तः दिनीगन्तो जनितामक्षेतोतिमाच्यावगामोपतेन कोशं त्रातानो बोधिदेशान आपिरा विख्याता मरिडिता सौम्यानां सखा पिता पितृतामः पितॄणां कर्ते एव लोकमोषते वागोधाः सखीगता माविता बोधिसखा गृणाडगिन्द्रस्तुवते विगोधाः अयं ह्याते चक्रमासबाधा आभिषमेभिर्महयं तगिन्द्र स्तुतगिन्द्रो मघवायद्धा वृत्रा भूरीन्येको प्रतीनिहन्ति अस्य प्रियो जारिताय सुशर्मन्नकृदेवा वारयं तेरमर्ताः एवानगिन्द्रो मघवा विरप्शीकरत् सत्याचर्षनिधिता नर्वा त्वं राजा जनुषान्धे ह्यस्मे अधिशवो माहेन यज्जारित्रे नोष्टुतयं दृणो गृणानगिशं चरित्रे नद्यो ओनपीपेः अकारिते हरिवो ब्रह्मणव्यं धिया स्यामरथ्य सदासाः अयं पन्था अनो वित्तः पुराणो गतो देवा उदुजागन्त विश्वे अतश्चिदाजानिशेष्ट प्रवृद्धो मा मातरा मृगापत्तावेकः नाहमतो निरागा दुर्गहैतत्तेरश्चता पार्श्वान्निर्गामानि बहूनि मे अकृता कृत्वा निगुध्यैत्वेन सन्त्वेन पृच्छै परागते मातरमन्वाचष्टननानोगान्यनोगामानि त्वष्टुर्गृहे आपि वत्सोममिन्द्रशतधन्यं चम्बो असुतस्य किं शरदकृणवद्यं सहस्रं मासोदभारा शरदश्च पूर्वीः नहेन्वस्य प्रतिमा नमस्त्यन्तर्जाते शूतये जनित्वाः अवद्यमेव मन्यामाना गुहा आकरेन्द्रं माता वीर्येणान्यरिष्टम् अथोदस्तात् स्वयमग्नं वसान् आरोदासि अपृणाज्जागामानः एता अर्षं चललाभवन्तीर्ऋतावारीरिव सङ्क्रोशामानाः एता विप्रच्छ किमिदं भानन्ति कमापो अद्रिं परिधिं रोदन्ति किमुष्वदस्मै निविदो भणन्तेन्द्रस्यावद्यं धीदशन्त आपाः मैतान् पुत्रो माहतावधेन वृत्रञ्जा घन्वाङ् आसृतद्विसिन्धोन ममच्चनत्वा आगवतिः परास ममच्चनत्वा आकुशवा आजगार ममच्चिदापशिशावे ममृढिर्ममच्चिदेन्द्रः सहसोदा तिष्ठते ममच्चनते मखवन्व्यं सोनवि विद्वाङ् अपहनो जघान अधानविद्ध उत्तारो बभूवाञ्छिरो दासस्य सम्पीनग्वधेन वृष्टिः सासुवस्थवेरं तवागामानाधृश्यं वृषभं त्वं रमिन्द्रम् अरेढं वत्सं चरथा आगमाता स्वयं गातुं तन्वा इच्छमानम् उत माता माहिषमन्वामेन दमे त्वा दहति पुत्रदेवाः अथाब्रवीत् पुत्रमिन्द्रो हनिष्यं सखे विष्णोवितरं विक्रामस्व कस्ते मातरं विधवामचक्रच्छयं कस्त्वामाजिघां सच्चरन्तं कस्ते देवो अधिमार्डीक आसीत् यत्प्राक्षीणाः पितरं पादगृह्य अवर्त्याशुना आन्त्राणि पेचेन देवेषु विदयमर्डितारम् अपश्यन् जागाममाहीयमानामधा मे श्येणो मध्वाजा भार एवा त्वामिन्द्रवज्रिन्नत्र हरिः ओम्।